ङ्गम् हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणन्तमालम् अङ्गीकृताखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गल मुग्धा मुहुर्विदधती वदने मुरारेः प्रेमत्र प्रणिहितानि गता गतानि मालादृशान् महोत्पलेया सा मे श्रियम् सागरसम्भवायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्द कन्दमरिमेषमनङ्गतन्त्रम् आकेकर स्थित भूत्यै भवेन्मम बाह्वन्तरे हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमला लयाः कालाम्बुदालि ललितोरसि कैटभारेः धाराधरे स्फुरति या तटि वा मातुः समस्त जगता महनीय मूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तम् पदम् प्रथमतः खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापते तदिह मन्थरमीक्षणा मकरालय कन्यकायाः विश्वामरेन्द्र पद विभ्रमदान दक्षम् आनन्दहेतुरधिकम् मुरविद्विषोऽपि